वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात्। श्रीलक्ष्मी हयग्रीवसहस्रनामस्तोत्रम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परशतम् विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। श्रीकाश्यप उवाच तात मे श्रीहयग्रीव नाम्नां साहस्रमुत्तमम् अध्येतुं जायते काङ्क्षा तत्र।